ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। आकारान्तः स्त्रीलिङ्गः रमाशब्दः प्रथमा विभक्तिः रमा रमे रमाः। द्वितीया विभक्तिः रमां रमे रमाः। तृतीया विभक्तिः रमया रमाभ्यां रमाभिः। चतुर्थी विभक्तिः रमायै रमाभ्यां रमाभ्यः। पंचमी विभक्तिः रमायाः रमाभ्यां रमाभ्यः। षष्ठी विभक्तिः रमायाः रमयोः रमाणाम्। सप्तमी विभक्तिः रमायां रमयोः रमासु। संबोधन प्रथमा हे रमे हे रमे हे रमाः। इकारान्तः स्त्रीलिङ्गः मतिशब्दः प्रथमा विभक्तिः मतिः मती मतयः। द्वितीया विभक्तिः मतिं मती मतीः। तृतीया विभक्तिः मत्या मतिभ्यां मतिभिः। चतुर्थी विभक्तिः मतये मत्यै मतिभ्यां मतिभ्यः। पंचमी विभक्तिः मतेः मत्याः मतिभ्यां मतिभ्यः। षष्ठी विभक्तिः मतेः मत्याः मत्योः मतीनाम्। सप्तमी विभक्तिः मतौ मत्यां मत्योः मतिषु। संबोधन प्रथमा हे मते हे मती हे मतयः। ईकारान्तः स्त्रीलिङ्गः नदीशब्दः प्रथमा विभक्तिः नदी नद्यौ नद्यः। द्वितीया विभक्तिः नदीं नद्यौ नदीः। तृतीया विभक्तिः नद्या नदीभ्यां नदीभिः। चतुर्थी विभक्तिः नद्यै नदीभ्यां नदीभ्यः। पंचमी विभक्तिः नद्याः नदीभ्यां नदीभ्यः। षष्ठी विभक्तिः नद्याः नद्योः नदीनाम्। सप्तमी विभक्तिः नद्यां नद्योः नदीषु। संबोधन प्रथमा हे नदी हे नद्यौ हे नद्यः। उकारान्तः स्त्रीलिङ्गः धेनुशब्दः प्रथमा विभक्तिः धेनुः धेनु धेनवः। द्वितीया विभक्तिः धेनुं धेनु धेनुः। तृतीया विभक्तिः धेन्वा धेनुभ्यां धेनुभिः। चतुर्थी विभक्तिः धेन्वै धेनवे धेनुभ्यां धेनुभ्यः। पंचमी विभक्तिः धेन्वाः धेनोः धेनुभ्यां धेनुभ्यः। षष्ठी विभक्तिः धेन्वाः धेनोः धेन्वोः धेनूनाम्। सप्तमी विभक्तिः धेनौ धेन्वां धेन्वोः धेनुषु।
संबोधन प्रथमा हे धेनो हे धेनु हे धेनवः ऊकारान्तः स्त्रीलिङ्गः वधूशब्दः प्रथमा विभक्तिः वधूः वध्वौ वध्वः द्वितीया विभक्तिः वधूं वध्वौ वधूः तृतीया विभक्तिः वध्वा वधूभ्यां वधूभिः चतुर्थी विभक्तिः वध्वै वधूभ्यां वधूभ्यः पंचमी विभक्तिः वध्वाः वधूभ्यां वधूभ्यः षष्ठी विभक्तिः वध्वाः वध्वोः वधूनां सप्तमी विभक्तिः वध्वां वध्वोः वधूषु संबोधन प्रथमा हे वधू हे वध्वौ हे वध्वः ऋकारान्तः स्त्रीलिङ्गः स्वसृशब्दः प्रथमा विभक्तिः स्वसा स्वसारौ स्वसारः द्वितीया विभक्तिः स्वसारं स्वसारौ स्वसृः तृतीया विभक्तिः स्वस्रा स्वसृभ्यां स्वसृभिः चतुर्थी विभक्तिः स्वस्रे स्वसृभ्यां स्वसृभ्यः पंचमी विभक्तिः स्वसुः स्वसृभ्यां स्वसृभ्यः षष्ठी विभक्तिः स्वसुः स्वसोः स्वसॄणां सप्तमी विभक्तिः स्वसरी स्वस्रोः स्वसृषु संबोधन प्रथमा हे स्वसः हे स्वसारौ हे स्वसारः ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः प्रथमा विभक्तिः माता मातरौ मातरः द्वितीया विभक्तिः मातरं मातरौ मातृः तृतीया विभक्तिः मात्रा मातृभ्यां मातृभिः चतुर्थी विभक्तिः मात्रे मातृभ्यां मातृभ्यः पंचमी विभक्तिः मातुः मातृभ्यां मातृभ्यः षष्ठी विभक्तिः मातुः मात्रोः मातॄणां सप्तमी विभक्तिः मातरि मात्रोः मातृषु संबोधन प्रथमा हे मातः हे मातरौ हे मातरः ऐकारान्तः स्त्रीलिङ्गः रैशब्दः प्रथमा विभक्तिः राः रायौ रायः द्वितीया विभक्तिः रायं रायौ रायः तृतीया विभक्तिः राया राभ्यां राभिः चतुर्थी विभक्तिः राये राभ्यां राभ्यः पंचमी विभक्तिः रायः राभ्यां राभ्यः षष्ठी विभक्तिः रायः रायोः रायां सप्तमी विभक्तिः रायी रायोः रासु संबोधन प्रथमा हे राः हे रायौ हे रायः ओकारान्तः स्त्रीलिङ्गः गोशब्दः प्रथमा विभक्तिः गौः गावौ गावः द्वितीया विभक्तिः गां गावौ गाः
तृतीया विभक्तिः गवा गोभ्यां गोभिः। चतुर्थी विभक्तिः गवे गोभ्यां गोभ्यः। पंचमी विभक्तिः गोः गोभ्यां गोभ्यः। षष्ठी विभक्तिः गोः गवोः गवाम्। सप्तमी विभक्तिः गवी गवोः गोषु। संबोधन प्रथमा हे गौः हे गावौ हे गावः। औकारान्तः स्त्रीलिङ्गः नौशब्दः। प्रथमा विभक्तिः नौः नावौ नावः। द्वितीया विभक्तिः नावं नावौ नावः। तृतीया विभक्तिः नावा नौभ्यां नौभिः। चतुर्थी विभक्तिः नावे नौभ्यां नौभ्यः। पंचमी विभक्तिः नावः नौभ्यां नौभ्यः। षष्ठी विभक्तिः नावः नावोः नावाम्। सप्तमी विभक्तिः नावी नावोः नौषु। संबोधन प्रथमा हे नौः हे नावौ हे नावः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे।